ॐ रौद्राय नमः ॐ सर्वाद्भुताय नमः ॐ श्रीमात्रे नमः ॐ योगानन्दाय नमः ॐ त्रिविक्रमाय नमः ॐ हरये नमः ॐ कोलाहलाय नमः ॐ चक्रिने नमः ॐ विजयिने नमः नमः ॐ ॐ जयवर्धनाय पञ्चासनाय नमः ॐ परब्रह्माय नमः ॐ अघोराय नमः ॐ घोरविक्रमाय नमः ॐ ज्वलन्मुखाय नमः ॐ ज्वालामालिने नमः ॐ महाज्वालाय नमः महाप्रभवे नमः ॐ निटलाक्षाय नमः सहस्राक्षाय नमः दुर्निरीक्षाय नमः प्रतापनाय नमः महादंशायुधाय नमः ॐ प्रज्ञाय नमः ॐ चण्डकोपाय नमः ॐ सदाशिवाय नमः ॐ हिरण्यकशिपुध्वंसिने नमः ॐ दैत्यदानभञ्जनाय नमः गुणभद्राय नमः ॐ महाभद्राय नमः ॐ बलभद्राय नमः ॐ सुभद्राय नमः ॐ करालाय नमः ॐ विकरलाय नमः ॐ विकर्त्रे नमः ॐ सर्वकर्तृकाय नमः ॐ शिंशुमाराय नमः ॐ त्रिलोकात्मने नमः ॐ ईशाय नमः ॐ सर्वेश्वराय नमः ॐ विभवे नमः ॐ भैरवाडम्बराय नमः ॐ दिव्याय नमः अच्युताय नमः ॐ कविमाधवाय नमः ॐ अधोक्षजाय नमः ॐ अक्षराय नमः ॐ शर्वाय नमः ॐ वनमालिने नमः ॐ वरप्रदाय नमः ॐ विश्वम्भराय नमः ॐ अद्भुताय नमः ॐ भव्याय नमः ॐ श्रीविष्णवे नमः ॐ पुरुषोत्तमाय नमः ॐ अनघास्त्राय नमः खास्त्राय नमः ॐ सूर्यज्योतिषे नमः सुरेश्वराय नमः सहस्रबाहवे नमः सर्वज्ञाय नमः सर्वसिद्धिप्रदायकाय नमः वज्रदंष्ट्राय नमः वज्रनखाय नमः ॐ महानन्दाय नमः परतम्पाय नमः ॐ सर्वमन्त्रैकरूपाय नमः सर्वमन्त्रविदारणाय नमः ॐ सर्वतन्त्रात्मकाय नमः ॐ अव्यक्ताय नमः नमः ॐ भक्तवत्सलाय नमः वैशाखशुक्लभूतोद्धाय नमः ॐ शरणागतवत्सलाय नमः उदारकीर्तये नमः ॐ पुण्यात्मने नमः ॐ महात्मने नमः ॐ चण्डविक्रमाय नमः वेदत्रयप्रपूज्याय नमः भगवते श्रीवत्साङ्काय नमः ॐ श्रीनिवासाय नमः जगद्व्यापिने नमः ॐ जगन्मयाय नमः ॐ जगत्पालाय नमः ॐ जगन्नाथाय नमः ॐ महाकायाय नमः ॐ द्विरूपभृते नमः ॐ परमात्मने नमः परं ज्योतिषे नमः ॐ निर्गुणाय नमः ॐ नृकेसरिणे नमः ॐ परतत्त्वाय नमः ॐ परन्धामाय नमः ॐ सच्चिदानन्दविग्रहाय नमः ॐ लक्ष्मीनृसिंहाय नमः ఓం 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 సర్వాత్మనే ధీరాయ పాలకాయ శ్రీ నృసింహస్వామి అష్టోత్తర శతనామావళి సంపూర్ణం ఈ వీడియో గనక మీకు నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి అలాగే మీ వాల్యుబుల్ కామెంట్స్ ని యూట్యూబ్ కామెంట్ బాక్స్ ద్వారా తప్పకుండా మాకు తెలియజేయండి అలాగే శ్రీవారి ఛానల్ ని తప్పకుండా